वनम् त्वयि जाता पराधाना त्वमेव शरणं शिवे शिवशक्त्या युक्तो यदि भवति शक्तः प्रभवितुम् न चेदेवं देवो न खलु कुशलः स्पन्दितुमपि अतस्त्वामाराध्याम् हरिहरः विरिञ्चादिभिरपि प्रणन्तुम् स्तोतुम् वा कथमकृतः पुण्यः प्रभवति तनीयां सम्पांसुम् तव चरणपङ्केरुहभवम् विरिञ्चिः सञ्चिन्वन् विरचयति लोकानविकलम् वहत्येनं सौरिः कथमपि सहस्रेण शिरसाम् हरः संशोध्यैनम् भजति भसितोद्धूलनविधिम् अविद्यानामन्तस्तिमिरमिहिरद्वीपनगरी जडानां चैतन्यस्तबकमकरन्दश्रुतिझरी दरिद्राणां चिन्तामणिगुणनिका जन्मजलधौ निमग्नानां दंष्ट्रा मुररिपुवराहस्य भवति त्वदन्यः पाणिभ्याम् अभयवरदो दैवतगणः त्वमेका नैवासि प्रकटितवराभीत्यभिनया भयात्रातुम् दातुम् फलमपि च वाञ्छासमधिकम् शरण्ये लोकानां तव हि चरणावेव निपुणौ हरिस्त्वमाराध्य प्रणत जन सौभाग्य जननी पुरानारी भूत्वा पुररिपुमभिक्षोभमनयत् स्मरोऽपि त्वां नत्वा रतिनयन लेह्येन वपुषा मुनीनाम् अप्यन्तः प्रभवति हि मोहाय महताम् धनुः पौष्पं मौर्वी मधुकरमयी पञ्चविशिखाः वसन्तः सामन्तो मलयमरुदायो धनरथः तथाप्येकः सर्वम् हिमगिरिसुते कामपि कृपाम् अपाङ्गा ते लब्ध्वा जगदिदमनङ्गो विजयते वणत्काञ्चीदामा करिकलभकुम्भस्तननता परीक्षीणा मध्ये परिणतशरश्चन्द्रवदना धनुर्बाणान् पासम् शृणिमपि दधाना करतलैः पुरस्ता दास्तां नः पुरमथितुराहो पुरुषिका सुधा सिन्धोर्मध्ये सुरविटपि वाटी परिवृते मणिद्वीपे नीपो पवनवति चिन्तामणिगृहे शिवाकारे मञ्चे परमशिव पर्यङ्कनिलयाम् भजन्ति त्वाम् धन्याः कतिचन चिदानन्दलहरी महीमूलाधारे कमपि मणिपूरे हुतवहम् स्थितं स्वाधिष्ठाने हृदि मरुतमाकाशमुपरि मनोबिभ्रूमध्ये सकलमपि भित्त्वा कुलपथम् सहस्रारे पद्मे सहरहसि पत्या विहरसे सुधाधारासारैः
चरणयुगलान्तर्विगलितैः प्रपञ्चं सिञ्चन्ति पुनरपि च साम्नाय महसः अवाप्य स्वां भूमिम् भुजगनिभमध्युष्टवलयम् स्वमात्मानं कृत्वा स्वपिशिकुलकुण्डे कुहरिणी। चतुर्भिः श्रीकण्ठैः शिवयुवतिभिः पञ्चभिरपि प्रभिन्नाभिः शम्भोर्नवभिरपि मूलप्रकृतिभिः चतुश्चत्वारिंशद्वसुदलकलास्रतिवलयत्रिरेखाभिः सार्धं तव शरणकोणाः परिणताः त्वदीयं सौन्दर्यं तुहिनगिरिकन्ये तुलयितुं कवीन्द्रा कल्पन्ते कथमपि विरिञ्चि प्रभृतयः यदा लौकोत्सुक्याद् अमरललना यान्ति मनसा तपोभिर्दुष्प्रापामपि गिरिशसायुज्य पदवीम् नरं वर्षीयांसं नयनविरसं नर्मसुजडं तवापाङ्गालोके पतितमनुधावन्ति शतशः कलद्वेणीबन्धाः कुचकलशविस्रस्तसिचया हठात् त्रुट्यत्काञ्च्यो विगलितदुकूला युवतयः क्षितौ षट्पञ्चाशद्विषमधिकपञ्चाशदुदके हुतासे द्वाषष्टिः चतुरधिकपञ्चाशदनिले दिवि द्विषट्त्रिंशन्मनसि च चतुष्षष्टिरिति ये मयूखास्तेषाम् अप्युपरि तव पादाम्बुजयुगम् शरज्योत्स्नां शुद्धां शशियुतजटाजूटमकुटां वरत्रासत्राण स्फटिकघुटिका पुस्तककरां सकृन्नत्वा नत्वा कथमिव सतां सन्निदधते मधुक्षीरद्राक्षा मधुरिमधुरीणाः पणितयः कवीन्द्राणां चेतः कमलवनबालातपरुचिं भजन्ते ये सन्तः कतिचितरुणामेव भवति विरिञ्चि प्रेयस्या तरुणतरशृङ्गारलहरी गभीराभिर्वाग्भिर्विदधति सतां रञ्जनममी सवित्रीभिर्वाचां शशिमणिशिलाभङ्गरुचिभिः वसिन्याद्याभिस्त्वां सहजननि सञ्चिन्तयति यः सकर्ता काव्यानां भवति महतां भङ्गिरुचिभिर्वचोभिर्वाग्देवी वदनकमलामोदमधुरैः तनुच्छायाभिस्ते तरुणतरणि श्रीशरणिभिः दिवं सर्वामूर्वीम् अरुणिमनिमग्नां स्मरति यः भवन्त्यस्यत्रस्यद्वनहरिण शालीननयनाः सहोर्वस्यावस्याः कति न गीर्वाणगणिकाः मुखं बिन्दुं कृत्वा कुचयुगमदस्तस्य तदधो हरार्धं ध्यायेद्यो हरमहिषिते मन्मथकलां ससद्य संक्षोभं
नयति वनिता इत्यतिलघुत्रिलोकीमप्यासु भ्रमयति रवीन्दुस्तनयुगाम् किरन्तीमङ्गेभ्यः किरणनिकुरुम्बामृतरसं हृदि माधत्ते हिमकरशिलामूर्तिमिव यः ससर्पाणां दर्पं समयति शकुन्ताधिप इव ज्वरप्लुष्टान् दृष्ट्या सुखयति सुधाधार शिरया तटिल्लेखातन्वीं तपनशशिवैश्वानरमयीं निषण्णां षण्णाम् अप्युपरि कमलानां तव कलां महापद्माटव्यां हृदितमलमायेन मनसा महान्तः पश्यन्तो ददति परमानन्दलहरीं भवानी त्वं दासे मयि वितरदृष्टिं सकरुणाम् इति स्तोतुं वाञ्छन् कथयति भवानी त्वमिति यः तदैव त्वं तस्मै दिशसि निजसायुज्य पदवीं मुकुन्द ब्रह्मेन्द्र स्फुटमकुटनीराजितपदां त्वया हृत्वा वामं वपुरपरितृप्तेन मनसा शरीरार्धं शम्भोरपरमपि शङ्के हृतमभूत् यदेतत्त्वद्रूपं सकलमरुणाभं त्रिनयनं कुचाभ्यामानम्रं कुटिलशशिचूडालमकुटम् जगत्सूते धाता हरिरवतिरुद्रक्षपयते तिरस्कुर्वन्नेत स्वमपि वपुरीश स्थिरयति सदा पूर्वः सर्वं तदितमनुगृह्णाति च शिवः तवाज्ञामालम्ब्य क्षणचलितयोर्भ्रूलतिकयोः त्रयाणां देवानां त्रिगुणजनितानां तव शिवे भवेत् पूजा पूजा तव चरणयोर्या विरचिता तथा हि त्वत्पादो द्वहनमणिपीठस्य निकटे स्थिता हेते सस्वन् मुकुलितकरोत्तं समकुटा विरिञ्चि पञ्चत्वं व्रजति हरिराप्नोति विरतिं विनाशं कीनासो भजति धनदो याति निधनं वितन्द्री माहेन्द्री विततिरपि सम्मीलितदृशा महासंहारेऽस्मिन् विहरति सति त्वत्पतिरसौ जपो जल्पशिल्पं सकलमपि मुद्रा विरचना गतिप्रादक्षिण्या क्रमणमसनाद्याहुतिविधिः प्रणामः संवेशः सुखमखिलमात्मार्पणदृशा सपर्यापर्याया सवभवतु यन्मे विलसितम् सुधामाप्यस्वाद्या प्रतिभयजरा मृत्युहरिणीं विपद्यन्ते विश्वे विदिशदमखाद्यादिविशदः कराळं यक्ष्वेलं कबलितवतः कालकलना न शम्भोस्तन्मूलं तव जननि ताटङ्कमहिमा किरीटं वैरिञ्चं परिहरपुरः कैटभभिदः कठोरे कोटीरे स्कलसि जहि जम्भारिमकुटं प्रणम्रे श्वेतेषु प्रसभमुपयातस्य भवनं
भवास्याद्भुत्ताने तव परिजनोक्तिर्विजयते स्वदेहोद्भूताभिर्घृणिभिरणिमाद्याभिरभितः निषेवे नित्ये त्वाम् अहमिति सदा भावयति यः किमाश्चर्यं तस्य विनयनसमृद्धिं तृणयतो महासंवर्ताग्निर्विरचयति नीराजनविधिम् चतुष्टस्यातन्त्रैः सकलमतिसन्धाय भुवनं स्थितत्सत्तत्सिद्धिः प्रसवपरतन्त्रैः पशुपतिः पुनस्वन्निर्बन्धाद् अखिलपुरुषार्थैकघटना स्वतन्त्रन्त्रे तन्त्रं क्षितिदलमवातीतरदिदम् शिवः शक्तिः कामः क्षितिरथरविशीतकिरणः स्मरोऽहंसश्चक्रः तदनु च परामारहरयः अमीहृल्लेखाभिः तिसृभिरवसानेषु घटिता भजन्ते वर्णास्ते तव जननि नामावयवताम् स्मरं योनिं लक्ष्मीं त्रितयमिदमादौ तव मनोः निदायैके नित्ये निरवधि महाभोगरसिकाः भजन्ति त्वां चिन्तामणिगुणनिबद्धाक्षवलयाः शिवाग्नौ जुह्वन्तः सुरभिघृतधाराहुतिशतैः शरीरं त्वं शम्भोः शशिमिहिरवक्षोरुहयुगं तवात्मानं मन्ये भगवति नवात्मानमनघम् अतस्शेषशेषी त्ययमुभयसाधारणतया स्थितत्सम्बन्धो वां समरसपरानन्दपरयोः मनस्त्वं व्योमत्वं मरुदसि मरुत्सारधिरसि त्वमापस्त्वं भूमिः स्वयि परिणतायां नहि परं त्वमेव स्वात्मानं परिणमयितुं विश्ववपुषा चिदानन्दाकारं शिवयुवतिभावेन बिभ्रुषे तवाज्ञाचक्रस्तं तपनशशिकोटिद्युतिधरं परं शम्भुं वन्दे परिमिलितपार्श्वं परचिता यमाराध्यन् भक्त्या रविशशिशुचीनामविषये निरालोके लोके निवसति हि भालोकभुवने विशुद्धौ ते शुद्धस्फटिकविशदं व्योमजनकं शिवं सेवे देवीमपि शिवसमानं व्यवसितां ययोकान्त्या यान्त्या शशिकिरणसारूप्यशरणे विधूतान्तर्ध्वान्ता विलसति च कोरीव जगति समुन्मीलत्संवित्कमलमकरन्दैकरसिकं भजेऽहं सद्वन्द्वं किमपि महतां मानसचरं यदालापादष्टादशगुणितविद्यापरिणतिः यदा दत्ते दोषाद् गुणमखिलमद्यः पयैव तव स्वाधिष्ठाने हुतवहमधिष्ठाय निरतं तमीडे संवर्तं जननि महतीं तां च समयां यदा लोके लोकान् दहति महति क्रोधकलिते दयार्ध्याया दृष्टिः
शिशिरमुपचारं रचयिति तटित्वन्तं सेक्त्या तिमिरपरिपन्धिस्फुरणया स्फुरन्नानारत्नाभरणपरिनद्देन्द्रधनुषं तव श्यामं मेघं कमपि मणिपूरैकशरणं निषेवे वर्षन्तं हरमिहिरतप्तं त्रिभुवनम् तवाधारे मूले सह समयया लास्यपरया नवात्मानं मन्ये नवरसमहाताण्डवनटम् उभाभ्यामेताभ्याम् उदयविधिमुद्दिश्य दयया सनाथाभ्यां जज्ञे जनकजननीमज्जगदिदं गतैर्माणिक्यत्वं गगनमणिभिः सान्द्रघटितं किरीटन्ते हैमं हिमगिरिसुते कीर्तयति यः सनीडे यच्छाया चूरणसबलं चन्द्रसकलं धनुःसौनासीरं किमिति न निबध्नाति धिषणां धुनोतु तं नस्तुलितदलितेन्दीवरवनं घनस्निग्धश्लक्ष्णं चिकुरनिकुरुम्बं तव शिवे यदीयं सौरभ्यं सहजमुपलब्धुं सुमनसो वसन्त्यस्मिन्मन्ये वलमथनवाटी विटपिनां तनोतु क्षेमं नस्तव वदनसौन्दर्यलहरी परिवाहस्रोता सरणिरिव सीमन्तसरणिः वहन्ती सिन्दूरं प्रबलकबरीभार तिमिरद्विषां वृन्दैबन्दीकृतमिव नवीनाथकिरणम् अराळै स्वाभाव्याद् दल्लिकलभसस्त्रीभिरलकैः परितन्ते वक्त्रं परिहसति पङ्केरुहरुचिं दरस्मेरे यस्मिन् दशनरुचिकिञ्जल्करुचिरे सुगन्धौ माद्यन्ति स्मरदहनचक्षुर्मधुनिहः ललाटं लावण्यद्युतिविमलमाभाति तव यत् द्वितीयं तन्मन्ये मकुटघटितं चन्द्रसकलं विपर्यासन्न्यासाद् उभयमपि सम्भूय च मिथः सुधालेपस्यूतिः परिणमतिराकाहिमकरः भ्रुवौ भुग्ने किञ्चित् भुवनभयभङ्गव्यसनिनी त्वदीये नेत्राभ्यां मधुकररुचिभ्यां धृतगुणं धनुर्मन्ये सव्ये तरकरगृहीतं रतिपते प्रकोष्ठे मुष्टौ च स्थगयति निगूढान्तरमुमे अहसूते सव्यं तव नयनमर्कात्मकतया त्रिया मां वामन्ते सृजति रजनीनायकतया तृतीया ते दृष्टिः दरदलितहेमाम्बुजरुचिः समाधत्ते सन्ध्या दिवसनिशयोरन्तरचरीम् विशाला कल्याणी स्फुटरुचिरयोध्या कुवलयैः कृपाधाराधारा किमपि मधुरा भोगवतिका अवन्ती दृष्टिस्ते
बहुनगर विस्तार विजया ध्रुवन्तत्तन्नामा व्यवहरण योग्या विजयते कवीनां सन्दर्भस्तबकमकरन्दैकरसिकं कटाक्षव्याक्षेप भ्रमरकलभौ कर्णयुगलम् अमुञ्चन्तौ दृष्ट्वा तव नवरसास्वादतरलौ असूया संसर्गाद् दलिकनयनं किञ्चिदरुणम् शिवे शृङ्गारार्द्रा तदितरजने कुत्सनपरा सरोषा गङ्गायां गिरिसचरिते विस्मयवती हराहिभ्यो भीता सरसिरुह सौभाग्यजननीं सखेषु स्मेराते मयि जननि दृष्टिः स करुणा गते कर्णाभ्यर्नं गरुतैव पक्ष्माणि दधति पुराम्भेतुश्चित्ता रसमरसविद्रावणफले इमे नेत्रे गोत्राधरपतिकुलोत्तं सकलिके तवा कर्णाकृष्टा स्मरसरविलासं कलयतः विभक्तत्रैवर्ण्यं व्यतिकरितलीलाञ्जनतया विभाति त्वन्नेत्रा हृदयमिदमीशानदयिते पुनः स्रष्टुं देवान् द्रुहिणहरिरुद्रानुपरतान् रजस्तत्त्वं बिभ्रत्तमयिति गुणानां त्रयमिव पवित्रीकर्तुं नः पशुपतिपराधीनहृदये दयामित्रैर्नेत्रैः अरुणधवलश्यामरुचिभिः नदसोणो गङ्गा तपनतनयेति ध्रुवमयं त्रयाणां तीर्थानाम् उपनयसि सम्भेदमनघम् निमेषोन्मेषाभ्यां प्रलयमुदयं याति जगति तवेत्याहुः सन्तो धरणिधरराजन्यतनये त्वदुन्मेषाज्जातं जगदिदमशेषं प्रलयतः परित्रातुं शङ्के परिहृतनिमेषा स्तव दृशः तवापर्णे कर्णे जपनयनपैशून्यचकिता निलीयन्ते तोये नियतमनिमेषाः सफरिकाः इयञ्च श्रीर्बद्धच्छदपुटकवाटं कुवलयं जहाति प्रत्यूषे निशिजविघटय्या प्रविशति दुसाध्रागी यस्याद् दरदलितनीलोत्पलरुचा दवीयां संदीनं स्नपय कृपया मामपि शिवे अनेनायं धन्यो भवति न च ते हानिर्यता वने वा हर्म्ये वा समकरनिपातो हिमकरः अराळन्ते पाळि युगळमगराजन्यतनये न केशामाधत्ते कुसुमशरकोदण्डकुतुकं तिरश्चीनो यत्र श्रवणपथमुल्लङ्घ्य विलसन् अपाङ्गव्यासङ्गो दिशति शरसन्धानधिषणाम् स्फुरद्गण्डाभोगा प्रतिफलिताटङ्कयुगळं चतुश्चक्रं मन्ये तव मुखमिदं मन्मथरथं यमारुह्य द्रुह्यत्यवनिरधमर्केन्दुचरणं महावीरो मारः प्रभथपतये सज्जितवते सरस्वत्या सूक्ति अमृतलहरी कौसलहरी पिबन्त्याः सर्वाणि
श्रवणचुलुकाभ्यामविरलं चमत्कारश्लाघा चलितशिरसः कुण्डलगणो जणत्कारैस्तारैः प्रतिवचनमाचष्ट इव ते। असौ नासावंसस्तु हिनगिरिवंसध्वजपटी त्वदीयो नेदीयः फलतु फलमास्माकमुचितं वहन्त्यन्तर्मुक्ताः शिशिरकरनिःश्वासगलितं समृद्ध्यायत्तासां बहिरपि च मुक्ता मणिधरः प्रकृत्या रक्ताया स्तव सुदति दन्तच्छदरुचे प्रवक्ष्ये सादृश्यं जनयतु फलं विद्रुमलता न बिम्बं तद्बिम्ब प्रतिफलनरागाधरुणितं तुलामध्यारोढुं कथमिव विलज्जेत कलया स्मितज्योत्स्नां जालां तव वदनचन्द्रस्य पिबतां चकोराणामासीत् अतिरसतया चञ्चुजडिमा अतस्ते सीतांसो अमृतलहरी माम्लरुचयः पिबन्ति स्वच्छन्दं निशि निशि भृशं काञ्जिकधिया अविश्रान्तं प्रत्युर्गुणगणकथाम्रेडन जपा पुष्पच्छाया तव जननि जिह्वा जयति सा यदग्रासीनायाः स्फटिकदुषदच्चच्च विमयी सरस्वत्या मूर्तिः परिणमति माणिक्यवपुषा रणे जित्वा दैत्यान्नपहृतशिरस्त्रैकवचिभिः निवृत्तैश्चण्डां सा त्रिपुरहर निर्माल्य विमुखैः विशाखेन्द्रोपेन्द्रैः शशिविशदकर्पूरसकला विलीयन्ते मातस्तव वदनताम्बूलकबलाः विपञ्च्या गायन्ति विविधमपदानं पशुपते त्वयारब्धे वक्तुं जनितशिरसा साधुवचने तदीयैर्माधुर्यैः अपलपिततन्त्रीकलरवां निजां वीणां वाणीं निचुलयति चोळेन निभृतम् कराग्रेण स्पृष्टं तुहिनगिरिना वत्सलतया गिरीशेणोदस्तं मुहुरधरपानाकुलतया कराग्राह्यं शम्भोर्मुखमुकुरवृन्तं गिरिसुते कथं कारं भ्रूमस्तव चुबुकमौपम्यरहितम् भुजाश्लेषा नित्यं पुरदमयितुः कण्टकवती तव ग्रीवा धत्ते मुखकमलनाळाश्रियमियं स्वतःश्वेता काला गरुबहुलजम्बालमलिना मृणालीलालित्यं वहति यदधोहारलतिका गळे रेखातिस्रो गतिगमकगीतैकनिपुणे विवाहव्यानद्धा प्रगुणगुणसङ्ख्या प्रतिभुवः विराजन्ते नानाविधमधुररागाकरभुवां त्रयाणां ग्रामाणां स्थितिनियमसीमान इव ते मृणाली मृद्वीनां तव भुजलतानां चतसृणां चतुर्भिः सौन्दर्यं सरसिजभवस्तौति वदनैः नखेभ्यः सन्त्रस्यन् प्रथममथनां दन्दकरिपो चतुर्णां शीर्षाणां सममभयहस्तार्पणधिया
नखानामुद्योतैर्नवनलिनरागं विहसतां कराणान्ते कान्तिं कथय कथयामः कथमुमे कयाचिद्वा साम्यं भजतु कलया हन्तकमलं यदि क्रीडलक्ष्मी चरणतललाक्षारसचणम् समं देवि स्कन्द द्विपवदनपीतं स्तनयुगं तवेदं नः खेदं हरतु सततं प्रस्नुतमुखं यदालोक्याशङ्का कुलितहृदयो हासजनकः स्वकुम्भौ हेरम्बः परिमृशति हस्तेन झटिति अमूते वक्षोजौ अमृतरसमाणिक्यकुतुकौ न सन्देहस्पन्दो नगपतिपताके मनसि नः पिबन्तौ तौ यस्माद् दविदितवधूसंगरसिकौ कुमारावद्यापि विरदवदनक्रौञ्चदळनौ अहत्यम्बस्तम्बेरमदनुजकुम्भः प्रकृतिभिः समारब्धां मुक्तां मणिभिरमलां हारलतिकां कुचा भोगोबिम्बा धररुचिभिरन्तः सबलितां प्रतापव्यामिश्रां पुरदमयितु कीर्तिमिव ते तव स्तन्यं मन्ये धरणिधरकन्ये हृदयतः पयः पारावारः परिवहति सारस्वतमिव दयावत्या दत्तं द्रविडशिशुरास्वाद्य तव यत्कवीनां प्रौढानाम् अजनिकमनीयः कवयिता हरक्रोधज्वाला वलिभिरवलीढेन वपुषा गभीरे तेनाभि सरसि कृतसङ्गो मनसि जहा समुत्तस्तौ तस्माद् अचलतनये धूमलतिका जनस्तां जानीते तव जननि रोमावलिरिति यदेतत्काळिन्दी तनुतरतरङ्गाकृतिशिवे वृषे मध्ये किञ्चित् जननि तव यद्भाति सुधियां विमर्धादन्योन्यं कुचकलशयोरन्तरगतं तनूभूतं व्योमा प्रविशदिवनाभिं कुहरिणीं स्थिरो गङ्गावर्तस्तनमुकुलरोमावलिलता कलावालं गुण्डं कुसुमशरतेजोहुतभुजः रतेर्लीलागारं किमपि तव नाभिर्गिरिसुते विलद्वारं सिद्धे गिरिशनयनानां विजयते निसर्गक्षीणस्य स्तनतटभरेण क्लमजुषो न मन्मूर्तेर्नारी तिलकसनके स्तृट्यत इव चिरन्ते मध्यस्य त्रुटिततटिनीतीरतरुणा समावस्थास्थेनो भवतु कुशलं शैलतनये कुचौ सद्यस्विद्यत्तटघटितकूर्पासभिधुरौ कषन्तौ दोर्मूले कनककलशाभौ कलयता तव त्रातुं भङ्गा दलमितिव लग्नं तनुभुवा त्रिधानद्धं देवी त्रिवलिलवलिवल्लिभिरिव गुरुत्वं विस्तारं क्षितिधरपतिः पार्वती निजात् नितम्बादाच्छिद्य
त्वयि हरणरूपेण निदधे हतस्ते विस्तीर्णो गुरुरयमशेषां वसुमतीं नितम्बप्राग्भरः स्थगयति लघुत्वं नयति च कवीन्द्राणां सुण्डान् कनककदळीकाण्डपटलीम् उभाभ्यामूरुभ्याम् उभयमपि निर्जित्य भवति सुरुत्ताभ्यां पत्युः प्रणति कठिनाभ्यां गिरिसुते विधिज्ञे जानुभ्यां विबुधकरिकुम्भ द्वयमसि पराजेतुं रुद्रं द्विगुणशरगर्भौ गिरिसुते निषङ्गौ जङ्घेते विषमविशिको बाढमकृता यदग्रे दृश्यन्ते दशसरफला पादयुगळी नकाग्रच्छद्मानः सुरमकुटसानैकनिशिता श्रुतीनां मूर्धानो ददति तव यौ शेखरतया ममाप्येतु मातः शिरसि दयया देहि चरणौ ययोपाद्यं पादः पशुपतिजटाजूटतटिनी ययोर्लाक्षा लक्ष्मी अरुणहरिचूडा मणिरुचिः नमो वाकं भ्रूमो नयनरमणीयाय पदयोः तवास्मै द्वन्द्वाय स्फुटरुचिरसालत्तकवते असूयत्यत्यन्तं यदभिहननाय स्पृहयते पशूनामीशानः प्रमदवनकङ्केलितरवे वृषा कृत्वा गोत्रा स्खलनमथ वैलक्ष्यनमितं ललाटे भर्तारं चरणकमले ताडयति ते चिरादन्तशल्यं दहनकृतमुन्मूलितवता तुलाकोटिक्वाणैः किलिकिलितमीशानरिपुणा हिमानि हन्तव्यं हिमगिरिनिवासैकचतुरौ निशायां निद्राणां निशिचरमभागे च विशदौ वरं लक्ष्मीपात्रं श्रियमतिसृजन्तौ समयिनां सरोजं त्वत्पादौ जननि जयतः चित्रमिह किम् पदन्ते कीर्तीनां प्रपदमपदं देवि विपदां कथं नीतं सद्भिः कठिनकमठीकर्परतुलां कदं वा पाणिभ्याम् उपयमनकाले पुरभिदा यदादायान्यस्तं दुषदि दयमानेन मनसा नखैर्नाकस्त्रीणां करकमलसङ्कोजशशिभिः तरूणां दिव्यानां असत इव ते चण्डिचरणौ फलानि स्वस्तेभ्यः किसलयकराग्रेण ददतां दरिद्रेभ्यो भद्रां स्वीयमनिसमह्नाय ददतौ ददाने दीनेभ्यः श्रियमनिसमासानुसदृशीम् अमन्दं सौन्दर्य प्रकरमकरन्दं विकिरति तवास्मिन् मन्दारा स्तबकसुभगे यातु चरणे निमज्जन्मज्जीवः करणचरणः षट्चरणताम् पदन्यासक्रीडा परिचयमिवारब्धुमनसः स्खलं तस्ते खेलं भवनकलहंसा न जहति अतस्तेषां शिक्षां सुभगमणिमञ्जीर प्रणितच्चलादाचक्षाणं
चरणकमलं चारुचरिते गतास्ते मञ्चत्वं द्रुहिणहरिरुद्रेश्वरभृतः शिवस्वच्छच्छाया कपटघटितप्रच्छदपटः त्वदीयानां भासां प्रतिफलनरागारुणतया शरीरी शृङ्गारो रसैव दृशां दोग्धिकुतुकम् अराळाकेशेषु प्रकृतिसरला मन्दहसिते शिरीषाभाचित्ते दृशदुपलशोभा कुचतटे वृषं तन्वी मध्ये पृथुरसिजारोहविषये जगत्त्रातुं शम्भोर्जयति करुणा काचिदरुणा कलङ्कः कस्तूरी रजनिकरबिम्बं जलमयं कलाभिः कर्पूरैः मरकतकरण्डं निबिडितम् अतस्त्वद्भोगेन प्रतिदिनमिदं रिक्तकुहरं विधिर्भूयो भूयो निबिडयति नूनं तव कृते पुरारातेरन्तः पुरमसिततत्त्वस्थचरणयो सपर्या मर्यादा तरलकरणानामसुलभा तथा ह्येते नीता शतमखमुखा सिद्धिमतुलां तव द्वारोपान्ता स्थितिभिरणिमाद्याभिरमरा कळत्रं वैधात्रं कति कति भजन्ते न कवयः श्रियो देव्याः को वा न भवति पतिः कैरपि धनैः महादेवं हित्वा तव सति सती नाम चरमे कुचाभ्यामासङ्गः कुरवकतरो रप्यसुलभः गिरामाहुर्देवीं द्रुहिणगृहिणीमागमविदो हरेः पत्नीं पद्मां हरसहचरीमद्रितनयां तुरीया कापि त्वं दुरधिगमनिस्सीममहिमा महामाया विश्वं भ्रमयसि परब्रह्म महिषी कदा काले मातः कथय कलितालक्तकरसं पिबेयं विद्यार्थी तव चरणनिर्णे जनजलं प्रकृत्या मूकानाम् अपि च कविताकारणतया कदा धत्ते वाणी मुखकमलताम्बूलरसताम् सरस्वत्या लक्ष्म्या विधिहरिसपत्नो विहरते रतेः पातिव्रत्यं शिथिलयति रम्येन वपुषा चिरञ्जीवन्नेव क्षपितपशुपाशव्यतिकरः परानन्दाभिख्यं रसयति रसं त्वद्भजनवान् प्रदीपज्वालाभिर्दिवसकरनीराजनविधिः सुधासूतेश्चन्द्रो फलजललवैरर्घ्यरचना स्वकीयैरम्भोभिः सलिलनिधिसौहित्यकरणम् त्वदीयाभिर्वाग्भिः स्तव जननि वाचां स्तुतिरियम् सौन्दर्यलहरी मुख्यस्तोत्रं सर्वार्थदायकं भगवत्पादसंक्लुप्तं पठेन्मुक्तो भवेन्नरः। सौन्दर्यलहरी समाप्तम्।